नमो नमः। बहु सुंदर रूपेण ह्यः अस्माकं समीक्षायाः विषयः स्थिरीकृतः। स्थितप्रज्ञः कः? अस्य उत्तरेण एवं कथयितुं शक्यते यत् पूर्वमेव अर्जुनेन कथितं, प्रश्नः पृष्टः, स्थितप्रज्ञस्य का भाषा, समाधिस्थस्य केशव, स्थितधिः किं प्रभाषेत, किमाशीत व्रजेत, किं किमाशीत व्रजेत किम्। स्थितप्रज्ञस्य भाषा कीदृशी भवति, स्थितधिः कथं प्रभासते इति प्रश्नः अर्जुनेन कृतः। श्रीभगवता उत्तरं दत्तं, प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतम्, आत्मनैवात्मना तुष्टः, स्थितप्रज्ञस्तदोच्यते, स्थितप्रज्ञस्तदोच्यते। भगवता उत्तरङ्गपि प्रदत्तं पञ्चपञ्चाशतश्लोके, प्रजहाति यदा कामान्। अत्र क्रियापदम् अस्ति प्रजहाति। यदा प्रजहाति नाम परित्यागं करोति, किं परित्यागं करोति? कामान्, कामः कामौ कामः, कामं कामौ कामान्। यदा कर्मणि द्वितीया, यदा कर्ता कामान् प्रजहाति। कामाः कुत्र भवन्ति? कामाः मनसि एव वर्तन्ते। हे पार्थ, यदा मनुष्यः मनोगतान् कामान् प्रजहाति, परित्यागं करोति, मनसि एव कामनाः भवन्ति। यदा मनुष्यः एतादृशान् कामान् परित्यजति, प्रजहाति, प्रजहनं करोति, परित्यागं करोति, पुनश्च किं करोति? आत्मनि एव आत्मना तुष्टः, आत्मनि एव आत्मना तुष्टः। आत्मनि नाम मनसि, सप्तमी एकवचने अधिकरणे सप्तमी, आत्मनि एव आत्मना तुष्ट, यः परमात्मनि संतुष्टः भवति। कथं संतुष्टः भवति? इन्द्रियाणां सर्वोपरि मनः वर्तते, पञ्चज्ञानेन्द्रियाणि, तेषां संग्राहकः मनः। यदा मनसा एव आत्मनि तुष्टिः दृश्यते, अत्र आत्मन् पदद्वयं प्रयोगं भवति। प्रथमात्मा, प्रथमात्मन् शब्द जीवात्मनः कृते, द्वितीयात्मन् शब्द इत्यत्र मनः वर्तते। यदा मनुष्यमनसा सन्तुष्टः वर्तते, प्रसन्नः वर्तते, आत्मनि एव आत्मना तुष्टः, यदा मनुष्य आत्मनि एव तुष्टः भवति, सन्तुष्टः भवति, आनन्दितः भवति, स्थितप्रज्ञस्तदुच्यते, तदा मनुष्यः स्थितप्रज्ञः कथ्यते। मनुष्यः तदा एव स्थितप्रज्ञः भवति यदा सः आत्मनि सन्तुष्टः भवति। स्थितप्रज्ञस्तदुच्यते, सः स्थितप्रज्ञः भवति यः आत्मनि सन्तुष्टः भवति। अर्थात् आत्मसन्तुष्टिः मनुष्यस्य प्रथमगुणः। मनुष्यः कः अपि भवतु नाम,
साधारणजनः भवतु अथवा विशेषः जनः भवतु, परन्तु सन्तुष्टिः सर्वादौ आवश्यकं भवति। आत्मसन्तुष्टिः, द्वितीयतः आत्मसन्तुष्ट्यर्थं कामाः मनसि न एव स्थातव्या, कामनाः मनसि न स्थातव्यः, मनसि कामनाः एव दूरं गन्तव्याः। मनुष्यस्य मनसि लोभः न स्थातव्यः, लोभः न स्थातव्यः, कामौ न स्थातव्यौ, कामः न भवेयुः, कामः न भवेत् कामौ न भवेताम्, कामः न भवेयुः सर्वे कामः दूरं गन्तव्याः। यदा कामः न भवन्ति तदा सन्तुष्टिः समायाति। सन्तुष्टिः किम् आनयति? मनः आनयति। यदा कस्यचित् मनुष्यस्य मनः निगृहीतं भवति, संयमितं भवति, तदा मनसा सह आत्मनः सम्बन्धः उत्तमः भवति। यदा एतादृशः उत्तमः सम्बन्धः वर्तते तदा मनुष्यः स्थितप्रज्ञः कथ्यते। सः स्थितप्रज्ञः भवति यः निष्कामौ भवति, सः स्थितप्रज्ञः भवति यः आत्मनि सन्तुष्टः भवति। अत्र शिक्षाद्वयं प्राप्यते। प्रथमतः मनुष्यस्य मनसि कामः न भवेयुः, द्वितीयतः मनसि सन्तुष्टता भवेत्। मनसि सन्तुष्टता, सन्तुष्टत्वं भवेत् इति यदि भवति तदा उत्तमम्। एवं जीवनम् अस्माभिः परिवर्तितव्यम्। अस्माकं मनसु निग्रहः भवेत्, अस्माकं मनसु कामः न भवेयुः, अस्माकं मनः सन्तुष्टं भवति, सन्तुष्टं भवेत्। यदि एतादृशः गुणः आत्मनि दृश्यते, मनुष्ये दृश्यते, तदा सः स्थितप्रज्ञः इति अहं कथयितुं पारयिष्यामि। स एव स्थितप्रज्ञः इति अहं न कथयामि, परमात्मना एव कथितं। नमो नमः।